ॐ श्रीगणेशाय नमः। श्रीविष्णवे नमः। शिवप्रोक्तं श्रीविष्णुस्तोत्रम्। मार्कण्डेय उवाच वाराहः कथितो ह्येयम् प्रादुर्भावो हरेस्तव। साम्प्रतं नारसिंहं तो प्रवक्ष्यामि निबोध मे। दिते पुत्रो महानासीत् हिरण्यकशिपुः पुरा। तपस्तेपे निराहारो बहुर्वर्षसहस्रकम्। तपस्तस्तस्य सन्तुष्टो ब्रह्मा तं प्राह दानवम्। वरं वरय दैत्येन्द्र यस्ते मनसि वर्तते। इत्युक्तो ब्रह्मणा दैत्यो हिरण्यकशिपुः पुरा। उवाच नत्वा देवेशं ब्रह्माणं विनयान्वितः। हिरण्यकशिपुरुवाच यदि त्वं वरदानाय प्रवृत्तो भगवन् मम। यद्यद्वृणोम्यहं ब्रह्मस्तत्तन्मे दातुमर्हसि। न शुष्केण न चान्द्रेण न जलेन न वह्निना। न काष्ठेन न कीटेन पाषाणेन न वायुना। नायुधेन न शूलेन न शैलेन न मानुषैः। न सुरैरसुरैर्वापि न गन्धर्वैर्न राक्षसैः। न किं नरैर्न यक्षैस्तु विद्याधरभुजङ्गमैः। न वानरैर्मृगैर्वापि नैव मातृगणैरपि। नाभ्यन्तरेण बाह्येतो नान्यैर्मरणहेतुभिः। न दिनेन च नक्तं च त्वत्प्रसादाद्भवेन्मृतिः। इति वै देवदेवेशं वरं त्वत्तो वृणोम्यहम्। मार्कण्डेय उवाच इत्युक्तो दैत्यराजेन ब्रह्मा तं प्राह पार्थिव। तपसा तव तुष्टोऽहं महता तु वरानिमान्। दुर्लभानापि दैत्येन्द्र ददामि परमाद्भुतान्। अन्येषां नीदृशं दत्तं तैरित्थं तपः कृतं। त्वत्प्रार्थितं मया दत्तं सर्वं ते चास्तु दैत्यप। गच्छ भुङ्क्ष महाबाहो तपसा मूर्जितं फलम्। इत्येवं दैत्यराजस्य हिरण्यकशिपो पुरा। दत्त्वा वरान्ययौ ब्रह्मा ब्रह्मलोकमनुत्तमम्। सोऽपि लब्धवरो दैत्यो बलवान् बलदर्पितः। देवान् सिंहान् रणे जित्वा दिवः प्राच्यावयद्भुवि। दिवि राज्यं स्वयं चक्रे सर्वशक्तिसमन्वितम्। मार्कण्डेय उवाच वाराहः कथितो ह्येयम् प्रादुर्भावो हरेस्तव। साम्प्रतं नारसिंहं तो प्रवक्ष्यामि निबोध मे। दिते पुत्रो महानासीत् हिरण्यकशिपुः पुरा। तपस्तेपे निराहारो बहुर्वर्षसहस्रकम्। तपस्तस्तस्य सन्तुष्टो ब्रह्मा तं प्राह दानवम्। वरं वरय दैत्येन्द्र यस्ते मनसि वर्तते। इत्युक्तो ब्रह्मणा दैत्यो हिरण्यकशिपुः पुरा। उवाच नत्वा देवेशं ब्रह्माणं विनयान्वितः। हिरण्यकशिपुरुवाच यदि त्वं वरदानाय प्रवृत्तो भगवन् मम।
यद्यद्वृणोम्यहं ब्रह्मस्तत्तन्मे दातुमर्हसि न शुष्केण न चान्द्रेण न जलेन न वह्निना न काष्ठेन न कीटेन पाषाणेन न वायुना नायुधेन न शूलेन न शैलेन न मानुषैः न सुरैरसुरैर्वापि न गन्धर्वैर्न राक्षसैः न किं नरैर्न यक्षैस्तो विद्याधरभुजङ्गमैः न वानरैर्मृगैर्वापि नैव मातृगणैरपि नाभ्यन्तरेण बाह्येतो नान्यैर्मरणहेतुभिः न दिनेन च नक्तं च त्वत्प्रसादाद्भवेन्मृतिः इति वै देवदेवेशं वरं त्वत्तो वृणोम्यहम् मार्कण्डेय उवाच इत्युक्तो दैत्यराजेन ब्रह्मा तं प्राह पार्थिव तपसा तव तुष्टोऽहं महता तु वरानिमान् दुर्लभानापि दैत्येन्द्र ददामि परमाद्भुतान् अन्येषां नीदृशं दत्तं तैरित्थं तपः कृतं त्वत्प्रार्थितं मया दत्तं सर्वं ते चास्तु दैत्यप गच्छ भुङ्क्ष महाबाहो तपसा मूर्जितं फलम् इत्येवं दैत्यराजस्य हिरण्यकशिपो पुरा दत्त्वा वरान्ययौ ब्रह्मलोकमनुत्तमम् सोऽपि लब्धवरो दैत्यो बलवान् बलदर्पितः देवान् सिंहान् रणे जित्वा दिवः प्राच्यावयद्भुवे दिवि राज्यं स्वयं चक्रे सर्वशक्तिसमन्वितम् मार्कण्डेय उवाच वाराहः कथितो ह्येयं प्रादुर्भावो हरेस्तव साम्प्रतं नारसिंहं तो प्रवक्ष्यामि निबोध मे दिते पुत्रो महानासीत् हिरण्यकशिपुः पुरा तपस्तेपे निराहारो बहुर्वर्षसहस्रकम् तपस्तस्तस्य सन्तुष्टो ब्रह्मा तं प्राह दानवम् वरं वरय दैत्येन्द्र यस्ते मनसि वर्तते इत्युक्तो ब्रह्मणा दैत्यो हिरण्यकशिपुः पुरा उवाच नत्वा देवेशं ब्रह्माणं विनयान्वितः हिरण्यकशिपुरुवाच यदि त्वं वरदानाय प्रवृत्तो भगवन् मम यद्यद्वृणोम्यहं ब्रह्मस्तत्तन्मे दातुमर्हसि न शुष्केण न चान्द्रेण न जलेन न वह्निना न काष्ठेन न कीटेन पाषाणेन न वायुना नायुधेन न शूलेन न शैलेन न मानुषैः न सुरैरसुरैर्वापि न गन्धर्वैर्न राक्षसैः न किं नरैर्न यक्षैस्तो विद्याधरभुजङ्गमैः न वानरैर्मृगैर्वापि नैव मातृगणैरपि नाभ्यन्तरेण बाह्येतो नान्यैर्मरणहेतुभिः न दिनेन च नक्तं च त्वत्प्रसादाद्भवेन्मृतिः इति वै देवदेवेशं वरं त्वत्तो वृणोम्यहम् मार्कण्डेय उवाच इत्युक्तो दैत्यराजेन ब्रह्मा तं प्राह पार्थिव तपसा तव तुष्टोऽहं महता तु वरानिमान् दुर्लभानापि दैत्येन्द्र
ददामि परमाद्भुतान् अन्येषां नीदृशं दत्तं तैरित्थं तपः कृतं त्वत्प्रार्थितं मया दत्तं सर्वं ते चास्तु दैत्यप गच्छ भुङ्क्ष महाबाहो तपसा मूर्जितं फलम् इत्येवं दैत्यराजस्य हिरण्यकशिपो पुरा दत्त्वा वरान्ययौ ब्रह्मलोकमनुत्तमम् सोऽपि लब्धवरो दैत्यो बलवान् बलदर्पितः देवान् सिंहान् रणे जित्वा दिवः प्राच्यावयद्भुवे दिवि राज्यं स्वयं चक्रे सर्वशक्तिसमन्वितम् मार्कण्डेय उवाच वाराहः कथितो ह्येयं प्रादुर्भावो हरेस्तव साम्प्रतं नारसिंहं तो प्रवक्ष्यामि निबोध मे दिते पुत्रो महानासीत् हिरण्यकशिपुः पुरा तपस्तेपे निराहारो बहुर्वर्षसहस्रकम् तपस्तस्तस्य सन्तुष्टो ब्रह्मा तं प्राह दानवम् वरं वरय दैत्येन्द्र यस्ते मनसि वर्तते इत्युक्तो ब्रह्मणा दैत्यो हिरण्यकशिपुः पुरा उवाच नत्वा देवेशं ब्रह्माणं विनयान्वितः हिरण्यकशिपुरुवाच यदि त्वं वरदानाय प्रवृत्तो भगवन् मम यद्यद्वृणोम्यहं ब्रह्मस्तत्तन्मे दातुमर्हसि न शुष्केन न चान्द्रेण न जलेन न वह्निना न काष्ठेन न कीटेन पाषाणेन न वायुना नायुधेन न शूलेन न शैलेन न मानुषैः न सुरैरसुरैर्वापि न गन्धर्वैर्न राक्षसैः न किं नरैर्न यक्षैस्तु विद्याधरभुजङ्गमैः न वानरैर्मृगैर्वापि नैव मातृगणैरपि नाभ्यन्तरेण बाह्येतो नान्यैर्मरणहेतुभिः न दिनेन च नक्तं च त्वत्प्रसादाद्भवेन्मृतिः इति वै देवदेवेशं वरं त्वत्तो वृणोम्यहम् मार्कण्डेय उवाच इत्युक्तो दैत्यराजेन ब्रह्मा तं प्राह पार्थिव तपसा तव तुष्टोऽहं महता तु वरानिमान् दुर्लभानापि दैत्येन्द्र ददामि परमाद्भुतान् अन्येषां नीदृशं दत्तं तैरित्थं तपः कृतं त्वत्प्रार्थितं मया दत्तं सर्वं ते चास्तु दैत्यप गच्छ भुङ्क्ष महाबाहो तपसा मूर्जितं फलम् इत्येवं दैत्यराजस्य हिरण्यकशिपो पुरा दत्त्वा वरान्ययौ ब्रह्मलोकमनुत्तमम् सोऽपि लब्धवरो दैत्यो बलवान् बलदर्पितः देवान् सिंहान् रणे जित्वा दिवः प्राच्यावयद्भुवे दिवि राज्यं स्वयं चक्रे सर्वशक्तिसमन्वितम् मार्कण्डेय उवाच वाराहः कथितो ह्येयं प्रादुर्भावो हरेस्तव साम्प्रतं नारसिंहं तो प्रवक्ष्यामि निबोध मे दिते पुत्रो महानासीत् हिरण्यकशिपुः पुरा तपस्तेपे निराहारो
बहुर्वर्षसहस्रकम् तपस्तस्तस्य सन्तुष्टो ब्रह्मा तं प्राह दानवम् वरं वरय दैत्येन्द्र यस्ते मनसि वर्तते इत्युक्तो ब्रह्मणा दैत्यो हिरण्यकशिपुः पुरा उवाच नत्वा देवेशं ब्रह्माणं विनयान्वितः हिरण्यकशिपुरुवाच यदि त्वं वरदानाय प्रवृत्तो भगवन् मम यद्यद्वृणोम्यहं ब्रह्मस्तत्तन्मे दातुमर्हसि न शुष्केन न चान्द्रेण न जलेन न वह्निना न काष्ठेन न कीटेन पाषाणेन न वायुना नायुधेन न शूलेन न शैलेन न मानुषैः न सुरैरसुरैर्वापि न गन्धर्वैर्न राक्षसैः न किं नरैर्न यक्षैस्तु विद्याधरभुजङ्गमैः न वानरैर्मृगैर्वापि नैव मातृगणैरपि नाभ्यन्तरेण बाह्येतो नान्यैर्मरणहेतुभिः न दिनेन च नक्तं च त्वत्प्रसादाद्भवेन्मृतिः इति वै देवदेवेशं वरं त्वत्तो वृणोम्यहम् मार्कण्डेय उवाच इत्युक्तो दैत्यराजेन ब्रह्मा तं प्राह पार्थिव तपसा तव तुष्टोऽहं महता तु वरानिमान् दुर्लभानापि दैत्येन्द्र ददामि परमाद्भुतान् अन्येषां नीदृशं दत्तं तैरित्थं तपः कृतं त्वत्प्रार्थितं मया दत्तं सर्वं ते चास्तु दैत्यप गच्छ भुङ्क्ष महाबाहो तपसा मूर्जितं फलम् इत्येवं दैत्यराजस्य हिरण्यकशिपो पुरा दत्त्वा वरान्ययौ ब्रह्मा ब्रह्मलोकमनुत्तमम् सोऽपि लब्धवरो दैत्यो बलवान् बलदर्पितः देवान् सिंहान् रणे जित्वा दिवः प्राच्यावयद्भुवे दिवि राज्यं स्वयं चक्रे सर्वशक्तिसमन्वितम् मार्कण्डेय उवाच वाराहः कथितो ह्येयं प्रादुर्भावो हरेस्तव साम्प्रतं नारसिंहं तो प्रवक्ष्यामि निबोध मे दिते पुत्रो महानासीत् हिरण्यकशिपुः पुरा तपस्तेपे निराहारो बहुर्वर्षसहस्रकम् तपस्तस्तस्य सन्तुष्टो ब्रह्मा तं प्राह दानवम् वरं वरय दैत्येन्द्र यस्ते मनसि वर्तते इत्युक्तो ब्रह्मणा दैत्यो हिरण्यकशिपुः पुरा उवाच नत्वा देवेशं ब्रह्माणं विनयान्वितः हिरण्यकशिपुरुवाच यदि त्वं वरदानाय प्रवृत्तो भगवन् मम यद्यद्वृणोम्यहं ब्रह्मस्तत्तन्मे दातुमर्हसि न शुष्केन न चान्द्रेण न जलेन न वह्निना न काष्ठेन न कीटेन पाषाणेन न वायुना नायुधेन न शूलेन न शैलेन न मानुषैः न सुरैरसुरैर्वापि न गन्धर्वैर्न राक्षसैः न किं नरैर्न यक्षैस्तु विद्याधरभुजङ्गमैः न वानरैर्मृगैर्वापि
नैव मातृगणैरपि नाभ्यन्तरेण बाह्येतो नान्यैर्मरणहेतुभिः न दिनेन च नक्तं च त्वत्प्रसादाद्भवेन्मृतिः इति वै देवदेवेशं वरं त्वत्तो वृणोम्यहम्। मार्कण्डेय उवाच इत्युक्तो दैत्यराजेन ब्रह्मा तं प्राह पार्थिव तपसा तव तुष्टोऽहं महता तु वरानिमान् दुर्लभानापि दैत्येन्द्र ददामि परमाद्भुतान् अन्येषां नीदृशं दत्तं तैरित्थं तपः कृतं त्वत्प्रार्थितं मया दत्तं सर्वं ते चास्तु दैत्यप गच्छ भुङ्क्ष महाबाहो तपसा मूर्जितं फलम् इत्येवं दैत्यराजस्य हिरण्यकशिपो पुरा दत्त्वा वरान्ययौ ब्रह्मलोकमनुत्तमम् सोऽपि लब्धवरो दैत्यो बलवान् बलदर्पितः देवान् सिंहान् रणे जित्वा दिवः प्राच्यावयद्भुवे दिवि राज्यं स्वयं चक्रे सर्वशक्तिसमन्वितम्।